श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री वेंकटेश द्वादश नाम स्तोत्रम्। संकल्पम्। अस्य श्री वेंकटेश द्वादश नाम स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्री वेंकटेश्वरो देवता इष्टार्थे विनियोगः। नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यः कमलायतलोचनः इन्दिरापति गोविन्द चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्री वेंकटेश्वरः। एताद्वादश नामानि त्रिसन्ध्यं या पठेन्नरः दारिद्र्य दुःख निर्मुक्तो धनधान्य समृद्धिमान् जनवश्यं राजवश्यं सर्वकामार्थ सिद्धिदम् दिव्य तेजः समाप्नोति दीर्घम् आयुश्च विन्दति ग्रहरोगादि नाशं च कामितार्थ फलप्रदम् इह जन्मनि सौख्यं च विष्णु सायुज्यमाप्नुयात्। इति ब्रह्मांड पुराणे ब्रह्मनारद संवादे श्री वेंकटेश द्वादश नाम स्तोत्रं समाप्तम्।